इदानीम् अग्रे गच्छामः। मम नाम श्रीरामः, अहं श्रीरामः। मम नाम श्रीरामः, अहं श्रीरामः। अहं छात्रः, अहं पुरुषः, अहं शिक्षकः, अहं भारतीयः। मम नाम श्रीरामः, अहं श्रीरामः, अहं छात्रः, अहं पुरुषः। श्रीहरि महोदय, भवान् कः? अहं मम नाम श्रीहरिः, अहं छात्रः, अहं भारतीयः, अहं भारतीयः छात्रः। तर्हि प्रश्नः भवान् कः? भवती का इति प्रश्नः। भवान् कः? भवती का? सर्वे वदन्तु भवान् कः? भवान् कः? भवती का? उत्तमं, सम्यक्, उत्तमम्। इदानीं पद्मावती भगिनी, भवती का? अहं पद्मावती, अहं भारतीयाः, अहं छात्रा, भारतीया। सम्यक्, उत्तमं। लक्ष्मी भगिनी, भवती का? मम नाम लक्ष्मी, अहं छात्रा। सम्यक्, एकमेकं वदतु। सम्यक्, चिन्ता नास्ति। इदानीं लावण्या भगिनी, भवती का? मम नाम लावण्या, अहं छात्रः। छात्रा इति अस्ति। अहं छात्रः, पुरुषः छात्रः, भवती छात्रा। इदानीं सर्वे अहम् इत्येव वदतु। मम नाम न आवश्यकम्, ओल्ड् सिलेबस् अभवत्। इदानीम् अग्रे गच्छामः। अस्तु, पद्मजा भगिनी, भवती का? अहं छात्रा। सर्वे छात्रा न वक्तव्यं, भिन्नं भिन्नं वक्तव्यं। भवती का? क्लू ददामि वा? यत्किमपि वदतु, सत्यं वा असत्यं वा चिन्ता नास्ति। अहं वैद्या, अहं सूचिका, अहं माता। समीचीनम्, अहं माता। समीचीनं। कमली भगिनी, भवती का? अहं महिला। महिला, समीचीनम्। इदानीं यः कोऽपि वदतु, मनोज महोदय वदतु, भवान् कः? महोदय, अहं राजकीयसेवकः। राजकीयसेवकः, बहु समीचीनं। पश्यतु, अस्माकं कल्पना एव अहं कः इति। शिल्पश्री भगिनी, भवती का? अहं गृहिणी। अहं गृहिणी। पूनम भगिनी, भवती का? अहं लेखिका। लेखिका। निलय, भवान् कः? अहं पुत्रः। अहं पुत्रः, सम्यक्। दिव्या भगिनी, भवती का? अहं भारतीय। भारतीया। अस्तु, इदानीं भिन्नं भिन्नं वदामः। सूचिका इति अस्ति, वैद्या अस्ति, और वैद्यः इति अस्ति। अन्यं किमपि वदन्तु। यः कोऽपि वदतु। श्रीहरि महोदय वदतु। अहं श्रीहरि महोदय। अहं सेवकः। सेवकः, बहु समीचीनं। रम्या भगिनी? अहं शिक्षिका। इन्द्रा भगिनी? अहं गृहिणी। बहु समीचीनं, गृहिणी। सम्यक्। श्रीलता भगिनी? अहं सङ्गीतशिक्षिका। सङ्गीतशिक्षिका, बहु समीचीनम्, उत्तममस्ति। देवीप्रसाद महोदय? अहं पुरोहितः। पुरोहितः, बहु सम्यक्। कृतिका भगिनी? अहं कृतिका। अहं संस्कृतं पठितुम् इच्छामि। अहं शिक्षकः, भवती वैद्या, भवती? अहं पाचका। पाचिका, बहु समीचीनं। पाचिका इति अस्ति, उत्तमं, सम्यक्। इदानीं यः कोऽपि वदतु। अहं छात्रा। छात्रा, बहु सम्यक्। अहं पुत्री। अहं पुत्री, सम्यक्। नेक्स्ट्। अहं चित्रकारी। चित्रकारी इति अस्ति। सर्वे एकवारं वदन्तु, चित्रकारी। चित्रकारः। बहु सम्यक्। अन्य कोऽपि वदतु। भवान् कः? भवती का? क्रीडिका। क्रीडिका, बहु सम्यक्। पश्यतु, सर्वे अन्म्यूट् कृत्वा शीघ्रं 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 वदन्तु। अहं
अहं भार्या अहं भार्या, बहु समीचीनं महोदय। अहं पुरोहितः, सम्यक्। अग्रे नेक्स्ट्। अहं ज्योतिष्यकारः। ज्योतिषकारः, बहु सम्यक्। अस्माकं मध्ये प्रसिद्धज्योतिषकारः अस्ति, श्रीहरिमहोदयः अस्ति। अग्रे। अहं लेखिका। ज्योतिष्यकारः। सम्यक्, अहं लेखिका, सम्यक्, उत्तमम्। अग्रे। अहं पुत्री। अहं पुत्री, बहु सम्यक्, उत्तमम्। पूर्वी अस्ति, पूर्वी पुत्री। अहं माता। अहं माता, अहं जननी। इदानीं यः कोऽपि जानाति वा माता अर्थं जानन्ति खलु? माता अर्थं जानन्ति? आं न? आम्, अस्तु। जननी? माता जननी, भेदः कः? नास्ति वा? अस्तु, तदेव संस्कृत। नास्ति चेत् किमर्थं पदद्वयं? तदेव संस्कृतस्य वैशिष्ट्यमस्ति। या जन्मं ददाति सा जननी, यः जन्मं ददाति सः जनकः। तर्हि अस्माकं सर्वेषां कृते जननी एका एव, जनकः एकः एव, परन्तु मातापिता यः कोऽपि भवितुम् अर्हति। अस्माकं रक्षणं यः करोति मम माता अस्ति, पिता अस्ति। अस्माकं जन्मं यः ददाति, या ददाति, जनकः जननी। मोस्ट ऑफ us इट इज द सेम पर्सन, परन्तु आवश्यकता नास्ति। अस्माकं बाल्यकालतः वर्धनपर्यन्तं कति जनाः अस्माकं रक्षणं कृतवन्तः, पोषणं कृतवन्तः, ज्ञानं दत्तवन्तः, मातापिता स्थाने उपविश्य दत्तवन्तः। कथं पश्यति संस्कृतस्य वैशिष्ट्यं? माता पिता जनकः जननी। अस्तु।